योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः भगवन्तः रसराजप्रभवः पूज्याः गुरवः पूज्याः सद्गुरवः तथा च संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः रसिकाः भावुकाः नित्यकर्मपरायणाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाः। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारम् आषाढमासे कृष्णपक्षे अष्टम्यां भृगुवासरे एतदनुसारं जुलै मासस्य 18 दिनाङ्के 25 वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारम् अस्माभिः काचित् विद्यायात्रा क्रियते। अत्र मङ्गलाचरणेन मङ्गलं भवति, अतः अस्माभिः एतस्य मङ्गलग्रन्थस्य मङ्गलाचरणपूर्वकं काचित् यात्रा विधीयते। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः अत्र प्रेरयन्ति स्वाध्यासापनयं कुरु। न केवलं प्रेरयन्ति अपि तु आदिशन्ति। महापुरुषाणाम् आदेशः तु अस्माभिः विना विचारं स्वीकर्तव्यः भवति। आज्ञा गुरूणां ह्यविचारणीया इति प्रसिद्धं वाक्यं वर्तते शास्त्रपरम्परायाः। तर्हि अत्र तु षोडशेषु श्लोकेषु भगवत्पादैः प्रोक्तं वर्तते यत् स्वाध्यासापनयं कुरु स्वाध्यासापनयं कुरु। मिथ्याज्ञानात् मुक्तो भव मिथ्याज्ञानात् निवृत्तो भव। मिथ्याज्ञानं ज्ञात्वा तद् अज्ञानं मिथ्याज्ञानं त्यज। तदर्थं यद्यत् कर्तव्यमस्ति तद् भगवत्पादैः तत्र उपायाः दर्शिताः सन्ति। तेषाम् उपायानां परिपालनं तदर्थं काचित् यात्रा एवं च पुरुषार्थः अस्माभिः कर्तव्यः भवति। तर्हि अस्माभिः यः ज्ञातं तत्त्वमस्यादिवाक्योऽथ ब्रह्मात्मैकत्वबोधतः ब्रह्मण्यात्मात्मदार्ढ्याय स्वाध्यासापनयं कुरु। अत्र भगवत्पादैः प्रोक्तं तत्त्वमसि इति महावाक्यम्। अत्र एकं मतं तथाप्यस्ति। यदा यदा तत्त्वमसि इति महावाक्यम् आगच्छति तदा तदा अन्येषां त्रयाणां महावाक्यानाम् अपि अन्वयः कर्तव्यः। सर्वेपि एकस्यैव महावाक्यस्य
अनुभूतिं करिष्यन्ति तथा नास्ति। विविधाः जनाः भवन्ति, साधकानां यात्रा विविधा भवति। कस्यचित् साधकस्य अज्ञाननिवृत्तिः प्रज्ञानं ब्रह्म इति वाक्येन भवेत्। कस्यचित् अहं ब्रह्मास्मि इति वाक्यस्य अनुभूतिं कश्चित् करिष्यति। कस्यचित् तत्त्वमसि इति महावाक्येन निवारणं भविष्यति, मिथ्याज्ञानात् सः निवृत्तो भविष्यति। एवं च कश्चित् अयमात्मा ब्रह्म इति महावाक्येन सह युक्तः भविष्यति। तर्हि सर्वेपि तत्त्वमसि इति महावाक्यस्यैव अनुभवं कुर्युः इति तु नियमः नास्ति। कारणं भिन्नरुचिरिः लोकः इति एकं वाक्यमस्ति। जनाः विविधाः सन्ति, तेषां रुचिः अपि भिन्ना भिन्ना भवति। अतः कस्य साधकस्य, कस्य उपासकस्य केन महावाक्येन वा कस्मिन् महावाक्ये रुचिर्भवेत् तत्तु स एव जानाति। तर्हि अस्माभिस्तु केवलम् एतदेव ज्ञेयमस्ति यदस्माकं यथा कथमपि अज्ञानं गच्छेत्, वयं मिथ्याज्ञानात् मुक्ताः भवामः वा अस्माकम् इच्छा तादृशीरस्ति। वास्तविकस्य यथार्थज्ञानस्य प्राप्तिः यदा कदापि भवेत्, किन्तु यद् अज्ञानमस्ति, यद् मिथ्याज्ञानमस्ति तत्तु गच्छेत् इति धिया अत्र उक्तम्। अतः अस्माभिः ज्ञातं ब्रह्मण्यात्मात्वदार्ढ्याय इति अस्माभिः अन्ते ज्ञातं वर्तते। तद् दृढं कर्तव्यमस्ति। एवं च दृढतापूर्वकं यदि इदं ज्ञानं स्थिरं भवति यद् अहं ब्रह्मणि स्थिरः अस्मि वा मम इच्छा अस्ति, ब्रह्मणि स्थिरत्वं बुभूषामि अर्थात् भवितुम् इच्छामि। अतः अत्र उक्तम् अहं ब्रह्मास्मि इति महावाक्यमपि अत्र आगच्छति। ब्रह्मण्यात्मात्वदार्ढ्याय इत्यस्मिन् पदे अहं ब्रह्मास्मि इत्यस्यापि अनुभवः कर्तव्यः वर्तते। अहं ब्रह्मास्मि इति कीटभ्रमरन्यायेन यथा मनुष्येण स्वजीवने कस्यचिदेकस्य मन्त्रस्य जपः अनवरततया कर्तव्यः वर्तते, यावत् सः मन्त्रः अजपाजपरूपेण न भवति। जाग्रतावस्थायां, सुषुप्तावस्थायां, वार्तालापे, संवादे, चर्चायां, सांसारिकजगति, व्यवहारजगति यत्र कुत्रापि अस्माकं स्थितिः भवति, आभ्यन्तरजगति तस्य एकस्य मन्त्रस्य जपः भवेत्। तर्हि अजपाजप इति उक्तं वर्तते तदर्थम्। एवं प्रकारेण कीटभ्रमरन्यायेन अहं ब्रह्मणः अंशः अस्मि, अहं ब्रह्म एव अस्मि, एतादृशी भावना दृढा कर्तव्या अस्ति। कदा भवति? अनवरततया तस्य चिन्तनं भवेत्। यथा एकः कीटः अनवरततया भ्रमरस्य चिन्तनं कृत्वा स्वयमपि भ्रमरत्वं प्राप्नोति, तद्वत् एतादृशं भवितुमर्हति इति कृत्वा उदाहरणं दत्तमस्ति। कदाचित् अस्माभिः विचार्यते इयं तु कल्पना अस्ति, मिथ्या अस्ति, एवं प्रकारेण भवितुं नार्हति, न भविष्यति, इत्थं किमपि भवति न भवति, एवं प्रकारेण कदापि न भवति। किन्तु तत्र कीटस्य उदाहरणं दत्तं। सः कीटः विवेकचूडामणिं न पठति, तथापि तस्य यत् लक्ष्यमस्ति, तस्य या बुभूषा अस्ति, भवितुम् इच्छा अस्ति, तस्य अनवरततया अखण्डचिन्तनमस्ति। अखण्डचिन्तनस्य उदाहरणमस्ति कीटः। तर्हि सः कीटः अखण्डचिन्तनेन यदि भ्रमरत्वं प्राप्नोति चेत् अयं जीवः अपि अखण्डचिन्तनेन ब्रह्मत्वं प्राप्तुं शक्नोति इति संभावना दर्शिता। एवं च व्यवहारजगति, वास्तविकजगति, बाह्यजगति एकम् उदाहरणमपि परमात्मना स्थापितं कीटस्य। तर्हि एवं प्रकारेण यदि अस्माभिः दार्ढ्याय दृढतापूर्वकमिदं क्रियते चेत्
अत्र दृढतापूर्वकं नाम शिवसङ्कल्पपूर्वकं, तदर्थं सङ्कल्पः कर्तव्यः भवति। अस्माभिरपि सङ्कल्पाः क्रियन्ते, किन्तु पश्चादग्रे गत्वा शिथिलाः भवन्ति। इदानीम् एवं प्रकारेण भवेद् वा न भवेत् चलिष्यति। सङ्कल्पः कृतः आसीत् किन्तु न भवति। सामान्य सङ्कल्पाः यदि अस्माभिः विचार्यन्ते चेदपि ज्ञातुं शक्यते। यदा अहं प्रातः 5 वादने जागरणं विधास्यामि इति इदानीं मया सङ्कल्पः कृतः, द्वितीयदिवसे कदाचित् जागरणं भवति, तृतीयदिवसे भवति, चतुर्थे दिवसे पुनः अद्य 5:30 वादने भवेत् चेत् का हानिः। एवं प्रकारेण शनैः शनैः सङ्कल्पः शिथिलः भवति। एवं प्रकारेण भोजनविषये, साधनाविषये, उपासनाविषये प्रतिदिनं मया एकस्य श्लोकस्य कण्ठस्थीकरणं कर्तव्यमस्ति इति मया सङ्कल्पः कृतः। भवतु रविवासरः अपि भवतु, किन्तु सङ्कल्पस्तु वर्तते यत् श्लोकः भविष्यति। कतिपयदिनानि यावत् एतत् सर्वं चलति, पुनः तत्र शैथिल्यम् आगच्छति। अतः दार्ढ्यमिति यदुक्तमस्ति तस्य विपरीतं रूपमस्ति शैथिल्यं। शिथिलता आगच्छति, प्रमादः आगच्छति, आलस्यं भवति। तर्हि सः सङ्कल्पः शिवसङ्कल्पः नास्ति। शिवसङ्कल्पः नाम सङ्कल्पः कृतः, पश्चात् तत्र दृढता आवश्यकी वर्तते, नैरन्तर्येण तत्र प्रतिबद्धता आवश्यकी वर्तते। तेन प्रकारेण भवति, पश्चात् सः सङ्कल्पः स्वयं व्यवहारे आगच्छति। पश्चात् सः सङ्कल्पः एव स्मारयति सर्वं, यद् एतद् भवता कर्तव्यमस्ति, एतद् भवता निर्णीतमस्ति, एवं च एवं प्रकारेण भवता एतावत्सु दिवसेषु कृतमस्ति चेत् अग्रे अपि त्वया विधातव्यम्, एवं प्रकारेण कर्तव्यम्। एकः नियमः, एकः सङ्कल्पः, एकः शिवसङ्कल्पः, एवं च पश्चात् तस्य दृढता, एतत् परमावश्यकं वर्तते। एतन्नास्ति इति कृत्वा मनुष्यः मनसः कार्यं करोति, न तु आत्मनः कल्याणाय करोति। मनः यथा कथयति तथा करोति। तर्हि मनस्तु तथैव प्रेरयिष्यति यत्र अस्माकं सङ्कल्पानां हानिः भवेत्। मनसः स्वभावः वर्तते, संशयात्मकं मनः अस्ति इति कृत्वा सः समये समये संशयोत्पादनं करिष्यति एव, किन्तु तन्मे मनः शिवसङ्कल्पमस्तु इति सङ्कल्पः कर्तव्यः। उन्नत्यै, प्रगत्यै, आत्मलाभाय, आत्मकल्याणाय, मिथ्याज्ञाननिवृत्त्यै सर्वं कर्तुं सङ्कल्पः एकः इति कृत्वा कर्मकाण्डजगति अपि प्रारम्भे एव यजमानस्य हस्ते जलं गृहीत्वा विप्राः सङ्कल्पं कारयन्ति। सङ्कल्पः अस्ति चेत् भवति। तद्वत् अस्माभिरपि स्वेन सह सङ्कल्पः कर्तव्यः। आङ्ग्लभाषायां यदि उच्यते चेत् कमिट्मेण्ट्। तर्हि एवं प्रकारेण अस्माभिः दार्ढ्येन, निश्चयेन, दृढसङ्कल्पेन, शिवसङ्कल्पेन, निरन्तरतया, निश्चिततया, सातत्येन, अनवरततया एवं प्रकारेण वक्तुं शक्यते। तस्य सङ्कल्पस्य परिपालनं क्रियते चेत् अनुभूतिः भवति। सः कीटः अद्य अहं भ्रमरत्वेन रूपान्तरितः भविष्यामि, पुनः श्वः न विचारयति, पुनः परश्वः न विचारयति, प्रपरश्वः विचारयति, ओ विस्मृतवान्, अद्य मया पुनः भ्रमरत्वं प्राप्तव्यमस्ति। एवं नास्ति। तस्य नैरन्तर्यं वर्तते, सातत्यं वर्तते। अनवरततया सः कीटः विचारयति, तदानीं न्यायः भवति। तेन कीटेन न उक्तं, विदुषेण कथितं यद् मम उपरि एकं न्यायनिर्माणं करोतु, तथापि विद्वद्भिः एकः न्यायः रचितः, कीटभ्रमरन्यायः। कदा? तस्य कीटस्य सातत्यम् अस्ति, नैरन्तर्यम् अस्ति, दार्ढ्यं वर्तते, सङ्कल्पः अस्ति, शिवसङ्कल्पः अस्ति, भवितुम् इच्छा अस्ति, तत् सफलं कर्तव्यमस्ति, साकारं कर्तव्यमस्ति, वास्तविकरूपेण लक्ष्यं वर्तते, ध्येयप्राप्तिः कर्तव्या अस्ति, एतादृशः निर्णयः अस्ति। तदानीं सः कीटः भ्रमरत्वं प्राप्नोति। एवमेव भ्रमरत्वं न प्राप्नोति तर्हि कीटः अपि पाठयति, मनुष्यं पाठयति। पठतु, मयि अपि एतादृशं किमपि अस्ति, पठतु। पश्चात् विद्वद्भिः निर्णयः कृतः, सत्यं कीटभ्रमरन्यायेन अहं ब्रह्मास्मि इति महावाक्यम् अवगन्तुं तस्य उदाहरणम् अस्माभिः देयं भवति। विचारयन्तु, कीदृशी स्थितिः तस्य कीटस्य, कीदृशी अवस्था तस्य कीटस्य।
तर्हि एवं प्रकारेण अत्र दार्ढ्याय अनेन अस्माभिः यद् अवगन्तव्यमस्ति तद् वयम् अवगच्छामः। एवं च मिथ्याज्ञानस्य निवारणं कर्तुं यत्नशीलाः भवामः वा भविष्यामः। ततः अग्रे भगवत्पादाः कथयन्ति अहं भावस्य देहेऽस्मिन् निःशेषविलयावधि सावधानेन युक्तात्मा स्वाध्यासापनयं कुरु। पुनः ध्रुववाक्यं तु तदेवास्ति, स्वाध्यासापनयं कुरु, किन्तु आदौ पदच्छेदः। अहं भावस्य देहे अस्मिन् निःशेषविलयावधि सावधानेन युक्तात्मा स्वाध्यासापनयं कुरु इति पदच्छेदः। एवं प्रकारेण एतस्य श्लोकस्य पदच्छेदः कृतः। इदानीं किं कथयति अयं श्लोकः? तर्हि केनचित् एकेन शिष्येण तथा पृष्टं स्यात्, भो गुरो कियत् कालपर्यन्तं मिथ्याज्ञानात् निवृत्तिः प्राप्तव्या, तस्य एका मर्यादा अस्ति, अवधिः अस्ति, समयमर्यादा अस्ति, कियत् कालपर्यन्तं? तर्हि भगवत्पादैः एवं प्रकारेण उक्तं स्यात् यावत् कालपर्यन्तम् अहं भावः नष्टः न भवति। अहं भावस्य देहेऽस्मिन्, अस्मिन् देहे अहं भावस्य यावत् कालपर्यन्तं स्थितिः वर्तते, सा स्थितिः यावत् कालपर्यन्तं पूर्णा न भवति, अर्थात् निःशेषविलयावधि अहं भावः नष्टः न भवेत्, तावत् पर्यन्तं त्वया यत्नः कर्तव्यः। मिथ्याज्ञानात् निवृत्तिः प्राप्तव्या अस्ति, कियत् कालपर्यन्तं? तर्हि अस्माभिः विचारः कर्तव्यः। कदाचित् अस्माकं मनसि विचारः आगच्छेत् यदस्माभिस्तु बहुभ्यः दिवसेभ्यः विवेकचूडामणेः श्रवणं क्रियते, इदानीं तु मम मिथ्याज्ञानं तु नष्टं जातम्, इदानीं मयि मिथ्याज्ञानं नास्ति। तर्हि समये समये द्रष्टव्यं यद् मयि अहं भावः वर्तते। भगवद्गीतायां भगवता प्रोक्तमस्ति अहंकार विमूढात्मा कर्ताहमिति मन्यते। यावत् कालपर्यन्तं कर्तृत्व भोक्तृत्व भावः अस्ति तावत् कालपर्यन्तम् अहंकारः अस्ति इति अस्माभिः अवगन्तव्यम्। अहं करोमि, मया क्रियते, अहं कृतवान्, अहं कृतवती, अहं करिष्यामि, मां विहाय अन्यः कर्तुं कः शक्नोति, कोऽन्योऽस्ति सदृशो मया, एतादृशाः भावाः यावत् कालपर्यन्तम् आभ्यन्तरजगति परिभ्रमन्ति तावत् कालपर्यन्तम् अहं भावः नष्टः इति अस्माभिः न स्वीकर्तव्यम्। अतः भगवत्पादे उक्तं यद् अयम् एकः भावः तादृशः अस्ति यः मनुष्यं पीडयति, तावत् कालपर्यन्तं सः ज्ञानं न प्राप्नोति यावत् कालपर्यन्तं तस्मिन् अहं भावः वर्तते। अतः परमात्मा कथयति यत् त्वया अहंता अपि त्याज्या, ममता अपि त्याज्या। सामान्यतया वक्तुम् अस्माभिः एतदुच्यते यद् अस्मत् शब्दे प्रथमा विभक्ति वर्तते तस्याः अपि त्यागः कर्तव्यः अस्ति, षष्ठी विभक्ति अस्ति तस्याः अपि त्यागः कर्तव्यः अस्ति। कारणम् अहम् इति प्रथमा एकवचनम् अस्मत् शब्दस्य, मम इति षष्ठी एकवचनम् अस्मत् शब्दस्य, एतयोः द्वयोः त्यागः कर्तव्यः वर्तते। द्वयोः पदयोः, अहं पदस्य मम पदस्य। कदाचित् कदाचित् अहम् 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 इति अस्माभिः क्रियते, अहं करोमि इति वृथाभिमान, स्वकर्मसूत्रे ग्रथितो हि लोकः। तर्हि एवं प्रकारेणापि इदमेकं चलति, चक्रं चलति। सुखस्य दुःखस्य न कोऽपि दाता परो ददाति इति कुबुद्धिरेषा, अहं करोमि इति वृथाभिमान, स्वकर्मसूत्रे ग्रथितो हि लोकः। तर्हि एवं प्रकारेण अहं भावः आगच्छति वा अहं भावः अस्ति वा अहम् अस्मि, अहम् अस्मि, अहम् अस्मि इति कृत्वा एतद् भवति, अहम् अस्मि इति कृत्वा एतद् जातं। मां विना अन्यः कश्चित् कर्तुं न शक्नोति, अतः अहंता इति। तर्हि सः मूढात्मा इति उक्तं वर्तते। अहंता अर्थात् सः मूढात्मा, भगवता उक्तं वर्तते। यः अहम् अहं करोति अहमहमिकया, भगवन्तं विहाय भगवन्तं विना अन्यः कोऽपि अहम् इत्यस्य पदस्य प्रयोगं कर्तुं न शक्नोति। परमात्मा वक्तुं शक्नोति यद् अहं सृष्टिं करोमि, अहं सृष्टिं पालयामि, अहं सृष्टेः संहारं करोमि, सः कर्तुं शक्नोति। कारणं सः कर्तुम् अकर्तुम् अन्यथा कर्तुं समर्थः अस्ति इति कृत्वा सः कर्तुं शक्नोति।
अस्माभिस्तु केवलं भोजनावसरे उच्यते अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः, तत्रापि अहं पदस्य अर्थः भगवान् वदति इति भावः कर्तव्यः अस्ति। भगवान् तत्र वैश्वानरः भूत्वा चतुर्विधम् अन्नं पचति, पचाम्यन्नं चतुर्विधं, किन्तु तस्मिन् समये अहं वैश्वानरः भवामि इति सः वदति। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं। तो पचामि, अहं पचामि, तर्हि तद् अहं सर्वनामपदं कस्मै प्रयुक्तं वर्तते? परमात्मने प्रयुक्तं वर्तते। सः कर्तुं शक्नोति। जीवाः अहम् इत्यस्य पदस्य प्रयोगं कर्तुं न क्षमाः। यदि कुर्वन्ति चेत् मूढात्मा वा ते सर्वेपि मूढात्मानः सन्ति। कर्ता अहम् इति मन्यते, कर्तृत्वभाव आगच्छति। भगवन्तं विहाय अन्यः किं कर्तुं शक्नोति? कः किं कर्तुं शक्नोति? अर्थात् कोऽपि किमपि कर्तुं न शक्नोति। ईश्वरः करोति, सर्वं करोति, सः करोति। एवं च कारयति। अस्माभिरपि कदाचित् किमपि क्रियते चेत् अहं करोमि इति न, ईश्वरः मया कारयति, एवं प्रकारेण वक्तुं शक्यते। सः एतद् ज्ञानं दुर्योधने आसीत्, सः उक्तवान्। एवं च साक्षात् भगवन्तम् उद्दिश्य तेन कथितं। दुर्योधनस्य इदं वचनम् एकं महत्त्वपूर्णं वर्तते। जानामि धर्मं न च मे प्रवृत्तिः, जानाम्यधर्मं न च मे निवृत्तिः, केनापि देवेन हृदि स्थितेन यथा नियुक्तोऽस्मि तथा करोमि। सः परमात्मा यथा मां योजयति तथा अहं करोमि। कर्तुं मम सामर्थ्यं नास्ति, कश्चित् कारयति इति कृत्वा करोमि इति लगति। सर्वे तथा विचारयन्ति यद् इदं दुर्योधनः इदं करोति वा दुर्योधनेन इदं क्रियते। किन्तु दुर्योधनः कथयति अहं न करोमि, केनापि देवेन हृदि स्थितेन। अहं तु विचारयामि महाभारतस्य यावन्तः श्लोकाः सन्ति तत्र दुर्योधनेन यावन्तः श्लोकाः उक्ताः स्युः तत्र अयं श्लोकः वा इदमेकं वाक्यं तस्य दुर्योधनस्य जीवनस्य महावाक्यमस्ति। अहं करोमि इति वृथाभिमानः इति दुर्योधनोऽपि जानाति यत् केनापि देवेन हृदि स्थितेन यथा नियुक्तोऽस्मि तथा करोमि। मम नियुक्तिः एव तेन तथा कृता वर्तते। यत् त्वया इदं कर्तव्यमस्ति चेदहं सम्यक् प्रकारेण तत् करोमि। तर्हि एतदेकं महावाक्यं दुर्योधनस्य महावाक्यं। सः अधार्मिकः किन्तु तथापि स्वीकरोति। अहं धर्मः कः एतदपि अहं जानामि, अधर्मः कः एतदपि अहं जानामि, किन्तु धर्ममार्गे मम प्रवृत्तिः न भवति। अधर्मम् अहं त्यक्तुं न शक्नोमि। मया प्रयासः कृतः, बहुभिः सम्बोधितः। कदाचित् धृतराष्ट्रः कथयति, कदाचित् विदुरः कथयति, कदाचित् पितामहः भीष्मः कथयति, कदाचित् कर्णः अपि मित्रत्वेन कथयति। स्वयं भगवान् श्रीकृष्णः आगत्य सम्बोधितवान्, किन्तु स एव कृष्णः, स एव परमात्मा मयि स्थित्वा मां प्रेरयति। भवतु अहम् उपदिशामि, किन्तु त्वया तु पूर्णतया अधर्मस्यैव आचरणं कर्तव्यमस्ति। कारणं तव तदेव दायित्वं वर्तते। त्वं तदेव कुरु, अहं तदेव करोमि। दुर्योधनस्य इदं वाक्यं बहु महत्त्वपूर्णं। केनापि देवेन हृदि स्थितेन यथा नियुक्तोऽस्मि तथा करोमि। पूर्वपदेन तु सर्वेपि प्रायः परिचिताः सन्ति यत् सः दुर्योधनः वदति जानामि धर्मं न च मे प्रवृत्ति, जानाम्यधर्मं न च मे निवृत्ति। अहम् अधर्ममपि जानामि, धर्ममपि जानामि, किन्तु धर्मस्य परिपालनं कर्तुं न शक्नोमि। अधर्ममपि जानामि, किन्तु त्यक्तुं न शक्नोमि। तर्हि प्रामाणिकतया तेन स्वीकृतं। भवतु दुर्योधनः यादृशः तादृशः आसीत्, किन्तु प्रामाणिकतया एतत् स्वीकृतं तेन, तद् महत्त्वपूर्णमस्ति। अत्र अस्माभिः ज्ञेयं वर्तते यावत् कालपर्यन्तम् अहं भावस्य पूर्णतया नाशः न भवति तावत् कालपर्यन्तम् एतस्य अखण्डतया चिन्तनं कर्तव्यमस्ति। पश्चात् उक्तं स्वाध्यासापनयं कुरु। तावत् कालपर्यन्तं त्वया जागृतेन भाव्यं। यदि त्वं जागृतः असि, प्रतिक्षणं प्रबुद्धः असि,
चेत् त्वया मिथ्या ज्ञानस्य निवारणं कर्तव्यमस्ति। कियत् कालपर्यन्तं कर्तव्यं? छात्रैः पृष्टं, शिष्यैः पृष्टं, कियत् कालपर्यन्तं? तर्हि उक्तं निःशेषविलयावधि। निःशेषविलयावधि, यावत् कालपर्यन्तम् अहं भावः निर्मूलः न भवेत् तावत् कालपर्यन्तं। तर्हि तस्य प्रमाणं कः दास्यति? प्रमाणपत्रं कः दास्यति? यदि एतस्य अहं भावः नष्टः, तत्र स्वयं प्रमाणितं न चलति। यदिदानीं मयि अहं भावः नास्ति, अहं कथयामि, स्वयं कथयामि, न चलति। भगवता वेदव्यासेनापि अहं भावः, ममता भावः नष्टः सञ्जातः वर्तते इति स्पष्टं कर्तुं शुकदेवः प्रेरितः। यत् जनकं गच्छ, राजानं जनकं प्राप्य यदि सः जनकः प्रमाणपत्रं ददाति चेदहं स्वीकरोमि, अहं न दास्यामि। भवतु मया एव भागवतं पाठितं, त्वया भागवतं पठितं, पूर्णतया अधीतं, ज्ञातम्। अधीतवान् द्वापरादौ पितुर्द्वैपायनादहम् इति स्वयं शुकदेवः वदति भागवते। इदं भागवतं नाम पुराणं ब्रह्म संहितम् अधीतवान् द्वापरादौ पितुर्द्वैपायनादहम्। किन्तु तथापि भागवतं पठित्वापि वेदव्यासेनैव भागवतं पाठितं, किन्तु प्रमाणपत्रं न दत्तं। यद् मया भागवतं पाठितमस्ति, अनेन सम्यक् प्रकारेण भागवतं पठितमस्ति इति अहं प्रमाणीकरोमि। एवं प्रकारेण प्रमाणपत्रं न प्रदत्तं वेदव्यासेन। प्रमाणपत्रं केन प्रदत्तं? जनकेन। तर्हि अहंता ममता निवारणस्यापि प्रमाणपत्रम् अन्यः कश्चित् प्रबुद्धपुरुषः एव दातुं शक्नोति इति कथनस्य तात्पर्यम्। किन्तु तावत् कालपर्यन्तं सावधानेन युक्तात्मा, मननशीलो भव, चिन्तनशीलो भव, निदिध्यासनशीलो भव, तावत् कालपर्यन्तं युक्तात्मा। तत्र तव संलग्नता भवतु, निरन्तरेण तत्र तव स्थितिः भवतु। यथा कश्चित् एकः गुरुः कथयति यत् त्वया भूम्याः खननं कर्तव्यमस्ति। कियत् कालपर्यन्तं कर्तव्यं भो गुरो? कियत् कालपर्यन्तं? यावत् जलं न निर्गच्छेत् तावत्। पश्चात् सः जानाति यदिदानीं मम लक्ष्यं जलप्राप्तिः वर्तते, तर्हि यथा खनन खनित्रेण नरो वारि अधिगच्छति तथा गुरुगतां विद्यां शुश्रूषुरधिगच्छति इति मनुस्मृतौ यथा उक्तं वर्तते द्वितीयाध्याये, तद्वत् अत्रापि उक्तं वर्तते। यद् जलप्राप्तिर्न भवेत्, जलं नागच्छेत् तावद् मया खननं कर्तव्यमस्ति इति लक्ष्यम् एकं प्राप्तं। पश्चात् सः शिष्यः मध्यमार्गे कदापि न पृच्छति यद् एतावत् खननं कृतम्, इदानीमपि कर्तव्यमस्ति। गुरुणा आदौ एव उक्तं जलं यावत् न निर्गच्छेत् तावत् खननं भवतु। पश्चात् यदि सपदि जलं निर्गच्छति चेदपि तस्य भाग्यम्। एवं च बहु दीर्घकालं यावत् परिश्रमः कर्तव्यः भवति, पश्चात् जलं निर्गच्छेत् चेदपि तस्मिन्नेव सर्वम्। किन्तु लक्ष्यं दत्तं गुरुणा, जलं न निर्गच्छेत् तावत् कालपर्यन्तं यथा खनन खनित्रेण, अर्थात् त्वया खननं कर्तव्यम्, तावत् कालपर्यन्तं खननं कर्तव्यम्। एवं प्रकारेण अत्रापि भगवत्पादैः उक्तं यत् कियत् कालपर्यन्तं स्वाध्यासापनयं कुरु, मिथ्या ज्ञानस्य निवृत्तिः मया कियत् कालपर्यन्तं कर्तव्या। तर्हि गुरुणा उक्तं यावत् कालपर्यन्तम् अहं भावः नष्टः न भवेत् तावत् कालपर्यन्तम् एकं लक्ष्यं दत्तम्। अतः अत्र भगवत्पादैः उक्तं तदर्थं सावधानेन भाव्यम्। मध्ये मध्ये सावधानतया अस्माभिः विचारः कर्तव्यः, स्वमूल्यांकनं कर्तव्यं। यदिदानीं मयि अहं भावः वर्तते, अन्तःकरणचतुष्टयं वर्तते, तत्र अहङ्कारः एव सर्वाधिकः जनान् पीडयति। सर्वेषु शब्देषु स एव विस्तृतः शब्दः वर्तते, तत्र अक्षराणि अधिकानि सन्ति। मनः द्व्यक्षरात्मकः शब्दः, बुद्धिः सार्धद्व्यक्षरात्मकः शब्दः, चित्तं सार्धद्व्यक्षरात्मकः शब्दः, अहंकारः चतुरक्षरात्मकः शब्दः। अतः सः शब्दः एव तादृशः अस्ति यत् तस्य
आधिक्यं वर्तते। सर्वाधिकं पीडयति अहङ्कारः एव। अहं तथा विचारयामि, मनः न पीडयति, बुद्धिः न पीडयति, चित्तं न पीडयति, ततोप्यधिकम् अहङ्कारः पीडयति। तस्य विस्तृतता एव वर्तते। अहङ्कारः तस्य सत्ता वर्तते, तस्य अधिकारः अस्ति, अतः सर्वाधिकं पीडयति इति कृत्वा अत्र भगवत्पादैः उक्तं यत् मनः यावत् नियन्त्रणं न प्राप्नोति तावत् कर्तव्यमिति भगवत्पादेन न उक्तं। बुद्धिः यावत् स्थिरा भवेत् तावत् त्वया स्वाध्यासापनयं कुरु इति न उक्तं। चित्तम् एकाग्रं भवेत् वा शुद्धं भवेत् वा निर्मलं भवेत् तावत् कालपर्यन्तं कर्तव्यमिति न उक्तं। किन्तु अहङ्कारः यावत् कालपर्यन्तं नष्टः न भवति तावत् कालपर्यन्तं त्वया एतत् कर्तव्यम् एतदेव भगवत्पादेन उक्तं। तर्हि अत्र अस्माभिः विचारः कर्तव्यः यद् अयम् अहङ्कारः एव मनुष्यं पीडयति। यदि मनुष्यः दुःखी भवति चेदपि तत्र कारणभूतस्तु अहङ्कारः भवति। मह्यं न पृष्टं, मह्यं न दत्तं, मम कृते एतादृशं न कृतम्, एवं प्रकारेण कुत्रचित् कुत्रचित् स्नेहभावः भवति इति कृत्वा अस्माभिः स्वस्थापना क्रियते। किन्तु सांसारिकैः जनैः सह यदा एवं प्रकारेण अस्माभिः व्यवहारः क्रियते चेत् तत्र मध्ये कारणभूतः भवति अहङ्कारः एव। अहङ्कारविमूढात्मा कर्ताहमिति मन्यते। यावदस्मासु कर्तृत्वभावः अस्ति तावत् कालपर्यन्तम् अहङ्कारः अस्ति इति अवगन्तव्यम्। अतः भगवत्पादैः इदं प्रोक्तम्। अतः सावधानेन त्वया युक्तात्मा, अत्र युक्तात्मा अर्थात् पूर्णचिन्तनेन, पूर्णमननेन, पूर्णनिधिध्यासनेन इति युक्तात्मा। अत्र आत्मा इत्यस्य अर्थः यस्य आत्मनः अस्माभिः ज्ञानं प्राप्तव्यमस्ति स आत्मा इति न। अयम् आत्मा ब्रह्म इत्यत्र आत्मशब्दस्य यः अर्थः अस्ति सः आत्मा इति न। युक्तात्मा, अत्र युक्तशब्दः महत्त्वपूर्णः अस्ति, अर्थात् चिन्तन मनन निधिध्यासनपूर्णः त्वं तादृशो भव। अहङ्कारं त्यज, तावत् कालपर्यन्तं स्वाध्यासापनयं कुरु। मिथ्याज्ञाननिवृत्त्यै त्वया तावत् कालपर्यन्तं पुरुषार्थः कर्तव्यः अस्ति, यत्नः कर्तव्यः अस्ति, यावद् अहङ्कारः नष्टः न भवेत्। यदा अहङ्कारः नष्टः भवति पश्चात् महापुरुषाः कथयन्ति यत् मनुष्यस्य कारणशरीरमपि नष्टं भवति। स्थूलशरीरं तु नष्टं भवति, श्मशानं गत्वा सर्वेपि अग्निसंस्कारं कुर्वन्ति तस्य मृतस्य शरीरस्य। सूक्ष्मशरीरमपि कदाचित् नष्टं भवति, किन्तु तृतीयं यदस्ति कारणशरीरं, तस्य एकं नाम अस्ति वासनाशरीरं, तस्य तृतीयं नाम अस्ति अहङ्कारशरीरं। सः अहङ्कारः यावत् कालपर्यन्तं नष्टः न भवति तावत् कालपर्यन्तं तत् कारणशरीरं नष्टं न भवति। पुनर्जन्मनः कारणं यत्र निहितं वर्तते इति कारणशरीरं। मनुष्ये यदि अहङ्कारः अस्ति, मया सह एवं प्रकारेण भवितव्यमासीत् किन्तु न जातम्, अहं पश्यामि, अहं द्रक्ष्यामि, अहम् अवलोकयिष्यामि, एतादृश अहङ्कारः अस्ति, सः एव अहङ्कारः पुनर्जन्मनः कारणं भवति। अतः कारणशरीरेपि यदि कारणं किमपि अस्ति चेत् कारणम् अहङ्कारः अस्ति। अतृप्तवासनानाम् अपि एकं कारणं वर्तते, किन्तु तत्रापि अहङ्कारः। ध्यायतो विषयान् पुंसः संगस्तेषुपजायते, संगात् संजायते कामः, कामात् क्रोधो विजायते, क्रोधात् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमः, स्मृतिभ्रंशात् बुद्धिनाशः, बुद्धिनाशात् प्रणश्यति। एतयोः द्वयोः श्लोकयोः मूले किम् अस्ति? अहङ्कारः अस्ति। तर्हि अत्र भगवत्पादैः उक्तं यद् अहं भावस्य देहेऽस्मिन्, अस्मिन् देहे, अस्माभिः यः देहः सम्प्राप्तः तस्मिन् देहे यावद् अहङ्कारः अस्ति, अन्यस्य अहङ्कारः नष्टः वा न इति ज्ञेयमस्ति इति न। अत्र भगवत्पादैः उक्तं त्वया यः देहः सम्प्राप्तः तस्मिन् देहे यः अहङ्कारः अस्ति सः अहङ्कारः यावत् कालपर्यन्तं निःशेषः न भवति।
निःशेषः नाम अशेषः। निर्मूलत्वम् असंगशस्त्रेण दृढ़ेन छित्त्वा पूर्णतया अहंकारस्य नाशः न भवेत् तावत् कालपर्यन्तं त्वया शास्त्रस्य चिन्तनं मननं निदिध्यासनं कर्तव्यम् एवं च स्वाध्यासापनयं कुरु इति भगवत्पादैः प्रोक्तम्। तर्हि अयमपि एकः उपायः भगवत्पादैः दर्शितः। वा एका अवधि प्रदत्ता, एकः अवधि अपि प्रदत्तः। तर्हि एवं प्रकारेण अस्माभिः चिन्तनेन मननेन निदिध्यासनेन भाव्यम्, आत्ममन्थनं कर्तव्यम् एतस्मिन् विषये। एवं च अहंभावरहितः अहं सञ्जातः वा अहं भवितुम् इच्छामि एतादृशं लक्ष्यं साधनीयम्। अन्यस्मै वक्तव्यं नास्ति, कथनीयं नास्ति यदिदं मम लक्ष्यम् अस्ति। विवेकचूडामणे अयं श्लोकः मया अधिगतः, इदानीं मम यात्रा तस्मिन् विषये चलति। अध्यात्मजगति तु यात्रा स्वयमेव चालनीया भवति, तत्र मध्ये मध्ये स्वयमेव मूल्याङ्कनं कर्तव्यं भवति। कदाचित् कश्चित् गुरुः स्वहस्तं मस्तके स्थापयति चेद् सपदि अहन्निवारणमपि भवति, अहङ्कारनिवृत्तिः भवति, वा हस्तः स्थापितः इदानीं तु अहङ्कारनिवृत्तः भविष्यामि एव, एतादृशः अपि एकः भावः भवति। तर्हि एवं प्रकारेण अहंभावस्य देहेऽस्मिन् निःशेषविलयावधि सावधानेन युक्तात्मा स्वाध्यासापनयं कुरु इति भगवत्पादैः प्रोक्तम्। अस्माभिरपि अद्य एतस्यैव मननं चिन्तनं निदिध्यासनं कर्तव्यमिति एकं कार्यम्, एवं च लक्ष्यमेकं यद् मयि अहंभावः न तिष्ठेत्। अस्तु, कालः सञ्जातः इति कृत्वा अयं जनः अत्रैव विरमति। द्वाभ्यां श्लोकाभ्याम् अस्माभिः सत्रमिदं भगवच्चरणयोः समर्प्यते। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।